पंचानन प्रहर निमित्त पूजन कर्म समय पंचम प्रहर अभिषेक कर्मारंभ क्रियते। ତସଲା ଅଛି ଏଠି। ଦିଟା ଥାଳିକି ଦେଲେ। ହଁ, ପାଣି ରହୁଛି। ହେଟା ନୁହଁ କୁହ, ହେଟା ନୁହଁ। ଇଏ ଛୋଟ ଥାଳି। ହଁ, ଏଠି ଧୋଇକି ଦିଅ। साई नामदेव कुमारस्य शिवं नामदेव कुमारस्य सर्वेषां परिवारजनानां सर्वेषां प्रतिजनानां सर्वेषां ग्रामजनानां सर्वाभीष्टसिद्धये सर्वदुरित खेलते नीलकण्ठेश्वर देव प्रसादात् अस्मिन् सङ्कल्पिते कर्मणि सिद्धयस्तु। शिव संकल्पमस्तु शुभं भवतु शुभं भवतु शुभानि भवतु। नमस्कारः। दूरमुदयति दूरं गमदति सुप्तस्य देवति ज्योतिषं ज्योतिरेकं। शुभं भवतु शुभं भवतु शुभानि भवतु कर्मणि श्रीरस्तु कुर्वन्तु। ओम आसन मन्त्रस्य मेरुपृष्ठं श्रीः छन्दसि कुर्मो देवता अनन्तविदं पृथिवीशक्त्यन्तरिक्षकिरणासने विनियोगः पृथिव्या धुता लोकादेवी त्वं विष्णुना धुता त्वं च धारमया नित्यं पवित्रवासनं गुरु वसुधे हेमगर्भासि शेषस्य परिसायिनी तव पृष्ठे पूजा कर्तुं गृहाणार्घ्य धरित्री मे चिदिरूपिणी महामाये दिव्य तेज समन्विते इष्टदेवी शिखामध्ये तेजबुद्धि कुरुष्व मे। वामे गुरुभ्यो नमः, परात्पर गुरुभ्यो नमः, परमेष्टि गुरुभ्यो नमः, परात्पर गुरुभ्यो नमः। दक्षिणे श्री अग्रे दुर्गाय पृष्ठे क्षेत्रपाल अधोनताय नमः, सम्मुखे नीलकण्ठेश्वर देवाय सपरिवाराय नमः। त्रैलोक्य रक्ष फट् स्वाहा इति तालत्रयं गुरुजात्। ओम इन्द्रमादि पातु पूर्वे आग्नेया अग्निदेवता जाम्ये यम सदा पातु नैऋते निरुति प्रभु पश्चिमे वरुण पातु वायवे वायुदेवता उत्तरे धनद पातु ऐशाने विश्वरं प्रभु ऊर्ध्वं पितामह पातु अधोनन्द विभूषदा एवं दशो दिशो रक्षा कुर्वन्तु देवतागणाः। ॐ शं नो देवी दशमन्त्रस्य सिन्धुनिपरुषिः गायत्री छन्द आपो वरुणो देवता जलाभिमन्त्रण विनियोग शं नो देवीरभिष्टय आपो भवन्तु प्रीतये संजोरविषबन्धुनः बन्धद्वारा दुराधर्षा नित्यपुष्टा करिषणीश्वरी सर्वभूतानां त्वामिहो भयश्रियं श्रियश्च ते लक्ष्मीपद्माभरत्रे हर्षणकत्राणि पैशानं पैशानं सर्वलोक्यपैशानं रसकलात्मने मध्यमण्डलाय नमः द्वादशसूर्यमण्डलाय नमः षोडशकला चन्द्रमण्डलाय वीक्षणानि संस्कृत्य मत्स्यमुदयं आच्छाद्य जलबिम्बाय विद्महे नीलरूपाय धीमहि तन्नो ओम शिव पंचाक्षर मंत्रस्य वामदेव पंक्ति छंद सांब सदा शिवो देवता नं बीजं मम शक्तिः मम यजमानस्य सर्वाभीष्ट सिद्धये पूजायां विनियोगः। ओम नं नं गुष्टाभ्यं नवमं तर्जनीभ्यं स्वाहा। ओम सिंह मध्याह्नं भूषणपाङ्गनामिकाभ्यं यं कनिष्ठाभ्यं भूषणहृदाय श्वासिकाभ्यस्त्राय फट हस्ते ध्यान पुष्पं गृहीत्वा ओम धवलवपुषमिन्दो बद्धपद्मासनस्थौ भुजय वलयहार भस्मदग्धाग्नवीरं हिरण्यपरशुपाणि चन्द्रमौळी त्रिनेत्रौ हृदयकमलमध्ये चिन्तये पञ्चवक्त्रौ। नमः शिवाय नीलकण्ठेश्वर देवाय। ओम रम्य सुशोभन दिव्य सर्वशुद्धं वरं सुं आसनं गृहाण देव उपवेशन हेतवे आसनं समर्पयामि। पादासनमया नतो जगदवन्द्य सनातन पादयोः स्थापनार्थाय पादासनं प्रतिगुह्यतां पाद्यौ उष्मलोक निर्मलं च सर्वसौगन्धिसंयुक्तं पादप्रक्षालनार्थाय दत्तं ते प्रतिगुह्यतां। तापत्रय हरदिभ्य परमानन्द विग्रह तापत्रय विनिमुक्त तवार्घ्यं कल्पयामि शिरसि अर्घ्यं स्वाहा। देवानामपि देवाय देवानां दैवताय च आचम्यं कल्पयामास सुधाराचमनीयं समर्पयामि। ततः पयस्नान ହେଇପଟେ ଠୁଲା ମେଞ୍ଚେ ଭଲ ଠୁଲା ଧୋଇଦେଲ ପରା। ओम कामधेनु समुद्भूतं सर्वेषां निबदं वरौ पावनं यज्ञ हेतुश्च पयस्नान प्रतिगुह्यतां शुद्धलोकेन स्नान। ହଁ, ତାପରେ ଦହି। पयमस्तु समुद्भूतं मधुराम्ल शशिप्रभं दध्यादित्य मया देव स्नानार्थं नमः शिवाय दध्नास्नपयन्ति स्नपय नवनीत समुद्पूर्णं सर्वसन्तोषकारकं घृततुभ्यं प्रदिश्यामि स्नानार्थं प्रतिगुह्यतां नमः शिवाय घृतेन स्नपयन्तु ते स्नपय। शुद्धोदक। स्नापयामि स्नापय। मधुस्नान। हाँ, आकुरस मधु पुष्परेणु समुत्पन्न सुस्वादु मधुरं मधु तेजपुष्टिकरं दिव्य स्नानार्थं प्रतिगुह्यतां मधुस्नानं समर्पयामि। शर्करा। इक्षुरसमिक्षुसारसमुद्धूता शर्करा पुष्टिकारिका मलापहारिका दिव्या स्नानार्थं प्रतिगुह्यतां नमः शिवाय शर्करालोकेन स्नपयन्ते स्नपय। ଏ ଯେଉଁ ଛୋଟ ଢାଳଟା ଥିଲା ଏତେ ଢାଳ ଦେଇଦିଅ। ଶୁଦ୍ଧୋଦକ। ଢାଳକୁ ଢାଳି ଦେଇକି ଦେଇଦେବ। ଏଇଟା ପତ୍ରରେ କେତେ ଥର ନମ୍ବର ନମ୍ବର କରୁଛ? ସେଗୁଡ଼ା ଢାଳି ଦେଇ ପାଣି ଦେଇଦେବ ଆଉ ଥରେ, ଆଉ କ'ଣ? ସେ 35 ଥର ହେଲାଣି ଠୋଲା ଢାଳ ସବୁ। ओम नमः शिवाय नीलकंठेश्वर महारुद्राय एष इक्षुरसेन स्नपयन्तु ते स्नपय। पुनः शुद्धोदकेन पंचामृतरे स्नान। पंचामृतमया नित्यं पयोदधि घृतं मधु शर्करा समायुक्तं च स्नानार्थं प्रतिगुह्यतां शुद्धोदकेन पुनः। भला तापर एटी चंदन पाणिरे गंधद्वारा दुराधर्षा नित्यपृष्टा करिषिणी ईश्वरी सर्वभूतानां त्वामिहो महेश्रियौ गंधदुकेन स्नपयन्ते स्नपय। शुद्धोदक। तापर ये अगुरु पाणी। ओम नमः उद्वर्तनमया दत्त चंदनं रजतियुतौ स्नापयाम सुरिश्रेष्ठ शुद्धानं सुदेतवे। शुद्धोदकेन स्नापनं। विजया ये भांग भांग दिଅ पति। କିଛି କାମ କରିବା ପାଇଁ ଆମ ଗାଧେଇକି ଚାଲ ଗୋଟେ ଲଡ଼ୁରେ ମିଶେଇକି ଖାଇଦେବ, ଜୀବନଟା ଖାଇବ। ଆସିକି ତ ଚାଲିଗଲେ ଆଉ କ'ଣ ସେ କହିଥିଲେ କିଏ କରିବ? ବିଭିନ୍ନ ମେଥଡ଼ ଅଛି, ସେ କେଉଁ କ'ଣ କହିଛନ୍ତି? ନାଇଁ, ଅଡ଼ଙ୍ଗ ଅଡ଼ଙ୍ଗରେ ତାହେଲେ କ'ଣ ଗୋଟେ ହେଇଥିବ। ଏରା ଔଷଧ ଫୌଷଧ ଯାହା ଖାଇବ କମିବ ନ କମିବ କିଛି କହିପାରିବେ। ସେ ଯେଉଁ ଗୋଟେ ଥର ଲଡ଼ୁରେ ଖାଇବ ଆଜୀବନ। ଆଉ ଷଣ୍ଢ ତଳି ସେ ଆଣି ସାରିଲେଣି, ସିଆଡ଼େ ଅଭିଷେକରେ ଅଛନ୍ତି। ଶିବ ପାଣି ଟିକେ ଦିଅ। ଶିବ ପ୍ରୀତି କରମ ଦମ୍ୟଂ ଦିବ୍ୟ ଭାବ ସମନ୍ୱିତ ସର୍ବକ୍ଷେମ କରମ ପୁଣ୍ୟଂ ବିଜୟା ବିଜୟା ବିଜୟାତ୍ରୀ ଚେତନାଥ ବିଜୟତେ ଶିବ ଧରିତ୍ରୀ। ଗଲା। ତାପରେ ଘର୍ଷଣ ଛେନା ହେଇଠୁ କଦଳୀ ମେଞ୍ଚେ ଆଣିବୁ 4-6ଟା, ଏ ଯେଉଁ ଗଦା ହେଇଛି ଭୋଗରେ। ଆଉ ଟିକେ କଦଳୀ ଦିଅ ତା ଦେହରେ। କଦଳୀ ଟିକେ ଦିଅ ଭଲ କିନି, ତା ଦେହରେ ସବୁ ଟିକେ ପକା। ଏଠି ଦିଅ। ଶ୍ରାବଣରେ ନହେଲେ କାର୍ତ୍ତିକରେ ହେବ, କାର୍ତ୍ତିକରେ ନହେଲେ ମାଘରେ ହେବ, ମାଘରେ ନହେଲେ ବୈଶାଖରେ ହେବ। 20 ବର୍ଷ। କାଳସର୍ପ ପୂଜା ଏଗୁଡ଼ା ସବୁ ହେଉଛି। ହଁ, କାଳସର୍ପ ଯେଉଁ ବଗଳାମୁଖୀ ଯେଉଁ କରୁଛନ୍ତି। ମହାଦେବ ଶମ୍ଭୋ ଓಂ ପ୍ରୌଢ଼ାହଂ ଯୌବନାସ୍तं विषय विषधरै पञ्चभिर्मर्मसन्धै दुष्टौ नष्टौ विवेकसुतरमधुमति स्वादसौख्येन सर्व शैवी चिन्ताविहीनं मम हृदयवपु मामवराधिरुह क्षन्तव्यमपराधं शिव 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 श्रीमहादेव शम्भो। वार्धक्येस्तेन्द्रियाणां विगतगतिमतिः साधिदैवाधितापि हम प्रापै रोगे वियोगे स्तनविगतवपु प्रौढहीनं च दीन्यौ मिथ्यामोहाविलासै भ्रमति मम मनो दुर्जटी ध्यानशून्यौ क्षन्तव्यमपराधं शिव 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 भो श्रीमहादेव शम्भो। ॐ नमो सद्यस्मातकरणं प्रतिपदगहनं प्रत्ययं वाकुलाख्यं श्रुतिं वार्ताकथं मे निजकुलविहिते ब्रह्ममार्गानुसारे नास्तो धर्मविचारश्रवणो नयो किं निदध्यासितव्यं क्षन्तव्यमपराधं शिव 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 भो श्रीमहादेव शम्भो। ନାଶ ଅଙ୍ଗନ୍ୟାସ କର୍ଣ୍ଣାଟକ ହୃଦୟନାଶ। ଅଳ୍ପ 18 ବର୍ଷ କାଳେ କାଳେ ନ୍ୟାସ କର 16 ନ୍ୟାସ। ଏଇଟାକୁ କରିପାରିବେ ଲୋକ। ଦେଖିବା ଖାଲି ଚାମୁଣ୍ଡା ମନ୍ତ୍ର ଟିକେ ଖାଲି ମଦରେ ଆହୁତି କରନ୍ତୁ। ଦେଖିବା ଖାଲି ଚାମୁଣ୍ଡା ମନ୍ତ୍ର ଖାଲି ମଦରେ ଆହୁତି କରିବ, ଅଙ୍ଗନ୍ୟାସ କରନ୍ୟାସ କରିବ, ତାପରେ ସମ୍ଭାଳି ପାରିବେ ଏ ଲୋକ? ମଶାଣି ପାଉଁଶରେ ପିତଳା କରିବେ, ଗୋବରକୁ ମଶାଣି ପାଉଁଶ ଗୋଳିକି ଚାମୁଣ୍ଡା ମୂର୍ତ୍ତି କରିକି ତଳେ ମାଟି ପିତଳା କରିକି ପୂଜା କରିକି ଜୀବନ୍ୟାସ ଦେଇକି ମଦରେ ଆହୁତି କରିବ। ପଇଡ଼ ଦିଅ। ओम नमः जाफलिनी अपला पुष्पाय च पुष्पिणी बृहस्पति प्रसादान मुञ्चन्ते हंसः नमः शिवाय नारिकेलोदकेन स्नपयन्तु ते स्नपय। जाफलिनी पुष्पाय च पुष्पिणी बृहस्पति प्रसादान नारिकेलोदकेन स्नापयामि स्नापय स्नापयामि स्नापय। बोला। ओम शतरुद्र इत्यस्य ध्यायस्य अघोर ऋषिः अनुतिष्ठुं छन्दः श्री महारुद्रो देवता अकार बीजोंकार शक्ति मकार कीलकं सर्वेषां यजमानानां सर्वाभीष्टसिद्धये अभिषेक कर्मणि विनियोगः। ओम मनोसमाजस्य बृहस्पतियज्ञं ददतु अरिष्टयज्ञं ददातु विश्वदेवा समागन्ध मे प्रतिष्ठ अंगुष्ठाभ्यां नमः। अपदग्नि समिदनानां प्रतिदिनं विवायते उषासं जहाइव प्रभयामुजिहानं प्रभानवशशीर्षते नाकचमच्छतर्जनिभ्यां स्वाहा। मूर्धनादिपरिति पृथिव्यां वैश्वानरमुतादतमग्नि कपि सम्राजमतिथिजनानामासन्नपात्रजननिदेवा मध्यानां बहुषट पषट ओमरमाणि देवरमणाच्छादयामि समस्ताराणामुदिनानुविरस्ता पुरर्वर्यो वरुणस्ते कुलन्दु जयन्द्रदेवामननामिकायहु विश्वत चक्षुरत विश्वत मुख विश्वत बाहुरत विश्वस्वात् संबाहुव्यं धमति संपते जाप्या भूमिजनन देव एक कनिष्ठाभ्यं भूषण मानस्तु केतन हेमानो आयुष्मान कुसुमान आश्वेष मानव विराट रुद्र वामन सदारुद्ध वामहे करदस्त्राय भट। हृदय नमः श्री सुश्वासिकाय कवचाय नेत्रद्वयाय वस्त्राय भट हस्ते ध्यान पुष्पं गृहीत्वा ॐ त्रिनेत्रं चतुर्भुजं सौम्यं शान्तं सर्वाभरणभूषितं नीलग्रीवं शशाङ्कचिह्नं शुद्धस्फटिकसन्नासं नागयज्ञोपवीतिनं व्याघ्रचर्मौतर्यकं कमण्डलवक्षसूत्रहस्त भयवरदहस्त त्रिशूलहस्त ज्वलद कपिलदत्ता शिखमुद्यत पाटिन अमृतेन परिपूतं दिव्यभोगसमाकुलं दिग्देवता समामुदं सुराश्रय नमस्कृतं वृषभस्कन्द समारूढम् उमादेहाधरारिणं नित्यं शुद्धं वसा नित्यं शाश्वतशुद्धं ध्रुवम् अक्षयमव्ययम् अव्यक्त विश्वरूपिणं श्रीरुद्रं ध्यायते। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। फिरे दियो। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ हरिः नमस्ते रुद्रमन्यमुददेशबाहुभ्यां नमः। ॐ जात रुद्र शिवा तनुरघोरा पापकासिन्त्वयनस्तु सन्तमया गिरिजन्तामि जागसि जामि सुगिरिसन्ते हस्ते विभस्तवे शिवं गिरितत्रं गुरुमाहि पुरुषं जगत् शिवेन वचोजागिरिछापदामसि यथानं शरमि जगते सुमदासत् अधिवक्तधिवक्ता पदं नगरंसु अहिमुश्च सर्वं जम्भयं सर्वाङ्गराज्यधान्यपराशुभ हस्तयजात सम्मरुणोत्तमत सुमङ्गल जेचेन गङ्गरुद्राहुवा भैकुति खुशिता सहस्रश वैशं भेडयमहे अशयव सर्वति नीलग्रीव विलोहित उदयन गोपदृशन्मण्यादिनः नमस्तु नीलग्रीवाय सहस्राख्याय मनुषे अधोज सहस्रानहन्तेभ्यो करं नमः। ब्रह्मसहस्रं भैरत्नजाङ्गासस्त ईशव परात भगो भव बीजं धनुं कपर्दिनो विशल्यमणमाउत अन्ये शरणस्य जायशवाभुरस्य निसङ्गति परिते धन्वान हेतिरस्मान् विश्वतः अध्वजैघ्युतिश्वासनिधेयौ जात हेतिमिनुष्टमहस्ते बोधेरनु तयास्मान् विश्वतमध्यामय परिभुजम् ओम अवतप्य धनष्टं सहस्राख्य सतेषु निशिष्य शल्यान मुखशिवन सुमनाभव नमस्तायुधाय नातताय धुष्णमे उभाव्यं मुदने नमो आहुव्यं नपदन्मने मानव महान्तमुतमानर्भकं मानव ख्यतं मुतमानुखितं मानवधिपितरं मुतमातृसह ओम मानव सुखेतन मानव आयुष्मान कुसुमानास्तु ईशः मानव विरान् रुद्रमुभामिनो वधिह विसन्तं सदा मित्वा हमामहे। ॐ नमः। ॐ नमो हिरण्यवाहवे स्नानं दिशं च पदये नमः। नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां पदये नमो। नमः सस्पिञ्जराय तुषिमते पथिनां पदये नमो। नमो हरिकेशाय पविदिने पुष्टानां पदये नमः। नमो वल्वुषाय व्याधिनां पदये नमो। नमो हसेति जगतां पदये नमः। नमो रुद्राय ददानक्षेत्राणां पदये नमो। सुताय हनन्देवनानां पदये नमः। नमो रोहिताय सपदे मुख्यानां पदये नमो। नमो मन्त्रिकार्य पदये नमो। मन्त्रिणे वाणिज्याय कक्षाणां पदये नमः। नमो उचे घोषाय कन्नदेपतिनां पदये नमः। नमः कृष्णाय तया धावते सत्त्वानां पदये नमो। नमः समानाय निव्याधिना अव्याधिनानां पदये नमः। कुकुभाय निसङ्गणेस्तनानां पदये नमो। नमो नमो इच्छते परिचरणानां पदये नमो। वञ्चते परिवञ्चते च स्थायुनां पदये नमो। निसङ्गणे कुमरितस्वराणां पदये नमः। नमः सुखाय वजिनाङ्गुसनमुसरां पदये नमो। नमो समितेभ्यो नक्षत्रेभ्यो विकृतानां पदये नमः। नमो श्रीगिरिजराकुलाञ्जन पदये नमो। नमो युग्मद्वेदनायो नमः। आत्मानभ्यो व्रतानभ्यो ददानभ्यो प्रतिदिन शभो नमः। आयसर्वे शभो नमः। नमो विश्वदेवे शभो नमः। सुपतिभ्यो जागद्भ्यो शभो नमः। नमो शयानिवासिनेभ्यो शभो नमः। निष्ठयोधावभ्यो शभो नमः। नमो स्वभावे स्वभावतिभ्यो शभो नमः। स्वदेशपतिभ्यो शभो नमः। नमो व्याधिनेभ्यो शभो नमः। नमो शभो नमः। नमो गणेभ्यो गणपतिभ्यो शभो नमः। प्रातर्भ्यो शभो नमः। नमो कुशेभ्यो शभो नमः। नमो विरूपेभ्यो शभो नमः। नमः सेनाभ्यो सेनानिभ्यो शभो नमः। नमो रथिभ्यो रथिभ्यो शभो नमः। नक्षत्रे संयुजो शभो नमः। नमो हदेवभ्यो शभो नमः। नमस्तकेवरतकारेभ्यो शभो नमः। नमः कुलाभ्यो कर्माभ्यो शभो नमः। नमः निष्ठभ्यो शभो नमः। नमः स्वनिभ्यो मृगेभ्यो शभो नमः। नमः स्वभ्यो शपतिभ्यो शभो नमः। नमः हुवाय च रुद्राय च नमः सर्वाय च पशुपतये च नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च वृत्तिकेशाय च नमः सहस्राख्याय च सत्त्वधन्य च गिरिशयाय च शिविष्टाय च नमः इष्टमाय च निस्मते नमो हर्षाय च वामनाय च नमः बृहते च वर्षे च नमः वृद्धाय च समृद्धे च ग्राय च प्रथमाय च नाश चाचिराय च शिखाय च सिद्धाय च नमः उर्माय च सावसनाय च नादयाय च दीप्याय च। नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः तन्याय च प्रगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः श्लोकाय च वसन्याय नमः सोभ्याय च प्रतिसज्जाय च नमः किञ्जाम्याय च किम्याय च नमः श्लोकाय च वसन्याय च नमः उर्वाय च कल्याय च भ्याय च नमः सर्वाय च प्रतिसर्वाय च नमः आसुसेनाय च चारुसुद्रुणाय च नमः सुराय च विभिन्ने च नमः वर्मिने च कवचिने च वर्मिणे च वरुधिने च नमः शुद्धाय च सुदर्शनाय च नन्दव्याय च हरण्याय च नमः दुष्टमे च पुरुषाय च निसङ्गिने च सुधिमते नमस्तिघ्ने च आयुधे च सद्भाय च सुधन्य च नमस्तुत्याय च बुद्ध्याय च पट्याय च नित्याय च नमः कुल्याय च सरस्याय च नमः नादयाय च वैषन्दाय च नमः कुप्याय च वट्याय च नमः विद्याय च जाप्याय च नमः विद्याय च विद्युत्ताय च नमः वर्षाय च वर्षाय च नमः मात्याय च रश्माय च वास्तुवाय च वास्तुवाय च नमः सुमाय च रुद्राय च नमः स्तम्राय च अरुणाय च ॐ नमः सङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमः केवधाय च दुर्योधाय च हन्त्रे हन्यस्य च नमः मुखेभ्यो रेखेभ्यो च नमः स्ताराय नमः सम्भवाय च मधुभाय च नमः संवराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः वाच्याय च वर्च्याय च प्रतरणाय च द्रोणाय च सिद्ध्याय च कुल्याय च ससप्याय च भन्याय च नमः शिखत्याय च प्रवजाय च किंशराय च क्षणाय च नमः कपर्दिने च पुलस्तिने च नमः हिरण्याय च प्रपद्याय च नमः रज्याय च गोष्ठ्याय च नमः स्थलपाय च नमः हृदयाय च नमः हुत्याय च निमिषाय च नमः कट्याय च घोरिष्ठाय च नमः शुष्काय च हरित्याय च नमः अङ्गुसभ्याय च दृश्याय च नमः लप्याय च लप्याय च नमः उर्वाय च शुभाय च नमः पर्णाय च पर्णसदाय च उत्कुर्वाणाय च विघ्नदाखिरते च रखिते च नमस्कुर्वे नमः विघ्नतेभ्यो देवानङ्गुरुदेभ्यो नमः विघ्नतेभ्यो नमः विघ्नतेभ्यो नमः अनिहतेभ्यो द्राप्यन्धस्पते दरिद्र निरलोहित आसं प्रजानमेशं पशूनां मम भुवरं मञ्जनं निन्दिनां मम इमा रुद्राय तपसे कपर्दिने ख्यात् खयत वीराय प्रभरामहे मतिः तथा समसति पचतुष्पदे पुष्पं विश्वं पुष्पं नामे अस्मिन् नादनं ॐ जाते रुद्र शिवा तनुः शिवा विश्वावेशति शिवा रुद्रस्य भेषजराणमुणदिवसे परिणहेतु रुद्रस्य प्रत्यात्परितस्य दुर्मतिमहिरात् अवस्त्रमगमघवत् व्यनस्तोऽमिधोस्तकाय दत्तनकाय मूढं मिढुष्टमसि गौतम शिवनो सुमना भव परमवृक्षाय निधाय कृतिवसानाथ विभ्रदागहि विकिरुद्र विलोहित नमस्तस्तु भगवदास्ते सहस्रंहेतस्मन्नुदा सहस्राणि सहस्रशुभास्तभेतय तासां मिशान भगवः राजिनां ताकृति असङ्ख्याता सहस्राणि निरुद्रधिमुम्यां तेषां सहस्रवध्वन्दनमसि अस्मिन् अहं तेभ्यः महत्यन्तर्भ्यन्तरिक्षभवादि तेषां सहस्रवध्वन्दनमसि निरदिवासि कण्डादिवारुपस्थिता तेषां सहस्रवध्वन्दनमसि नीलदिवासि कण्डासुरबाधक्षमात्रा तेषां सहस्रवध्वन्दनमसि जे मुख्येषु तस्मिन् जना नीलदिवाविलोहिताम् तेषां सहस्रवध्वनानि नमसि ॐ जे भूतानाम् अधिपतये विशिखाशकपर्दिन तेषां सहस्रवध्वनानि नमसि जे पथां बधिरक्षिणायुधायुधः तेषां सहस्रवध्वनानि नमसि जे तीर्थानि प्रचलन्ति सुखास्तानि सङ्गिण तेषां सहस्रवध्वनानि नमसि जन्मेषु बन्धुपात्रेषु विरोधनाना तेषां सहस्रवध्वनानि नमसि जयतावन्तश्च बह्याङ्गुशश्च दितस्त्रे तेषां सहस्रवध्वनानि नमसि नमस्तु रुद्रेभ्यो जयदेभ्यो जयन्ति सामर्थ्यमिषवः तेभ्यो दश प्राची दश दिशि दश दक्षिणा दश प्रति दश दिशि दश दिशि दशोर्धा तेभ्यो नमस्तु ते नमुडयन्तु ते नमवन्तु तेजस जग्दिस्मिंश्चानु दृष्टितमे सङ्गमे रत्नः नमस्तु रुद्रेभ्यो जयन्तरिखे संवादेश तेभ्यो दश प्राची दश दक्षिणा दश प्राची दश दिशि दशोर्धा तेभ्यो नमस्तु ते नमुडयन्तु ते नमन्तु ते जस्वंश्चानु दृष्टितमे सङ्गत्वः नमस्तु रुद्रेभ्यो जय पृथिव्यां सवर्णमिषवः एटी जेषामन्नमिषवः ओम तेभ्यो दश प्राची दश दक्षिणा दश प्रति दिशि चतुर्धा ଯଦି ଦରକାର ପଡ଼ିବ ଦେବ ତେଭ୍ୟ ନମସ୍ତୁ ते ନମୁନୟନ୍ତୁ ते ନମବन्तु ते जं दिष्माङ्गश्चानु दिष्ण्यं तद्मः नमस्ते रुद्रमन्यमौतदैशवे नमः बाहुभ्यं नमः जातिरुद्र शिवातनुरघोरा पापकाशिनी तयन तयान सन्त्वा सन्तमया गिरिसन्ता विजागसि जामिषु गिरिसंस्थे हस्ते व्यवस्थे शिवाङ्गिरि तत्राङ्कुरुमाहिङ्गुषि पुरुषं जगत् शिवे नमः सुराधा गिरिजापदामसि जथानं सर्वं जगदयसंकुसुमनासद अधिवक्तद अधिवक्तापधुदहिंस अहिंस सर्वं जम्मं सर्वासुरं असौजस्ताम्रौ तरुणौ तं समङ्गलः जे जेन रुद्राभिगति कुसिता सजवलं निमहे मम सजव सर्वति निलगिव विलोहित उतेन गोपदृशन दर्शनुदहाज सदुर्मुण्यादिनः नमस्तु निलगिवाय सहस्राख्याय विडुषे अतो जे सहस्रसत्त्वानहं तेभ्यो करं नमः प्रमुदस्तमुभयरत्नजं जासस्ते हस्तवै सम्राता भगवव विजन्मलोकपर्दिनो विशल्यवनमाहुत अन्ये सन्नस्य जायशवाभुरसति सङ्गति परिधन्वान हेतिरस्मानं विश्वतः अथो चेति देवस्मिन् देहितौ जाते मनुष्टमहस्ते मुगोते धनु तयास्मान् विश्वतो या परिभुज अवतव्यं सहस्राख्य सदेशः निशिच्य शल्यानं शिव शिवना सोना भव नमस्तायुधाय नातताय दुष्टमे उभाव्यङ्गुतने बाहुव्यङ्गतम धन्वने मानव महान्तमुतमानर्भकं मानवखितं मुनिमानवखितं। मानवधिपितरं नोत मातरं मानः बृहस्पतिः मानस्तु तनय मानो आयुष्मान गोषुमान आश्रयुषः मानव्यानरुद्रहामिनवधि हविषन्तं सदामित्वा हवामहे एषद निरुतभागस्तजुषस्व स्वाहाग्निनेत्रेभ्यो स्वाहाग्निनेत्रेभ्यो पुरसद्भ्यो स्वाहा जमनेत्रेभ्यो देवेभ्यो दक्षिणसद्भ्यो स्वाहा विश्वदेवनेत्रेभ्यो देवेभ्यो पश्चासद्भ्यो स्वाहा मित्रावरुणनेत्रेभ्यो वामरुणनेत्रेभ्यो वा उत्तरसदस्येभ्यो स्वाहा सोमनेत्रेभ्यो देवेभ्यो उपरिषद्भ्यो विश्वदेव स्वाहा जे देवाग्नेत्रा पुरसदस्येभ्यो स्वाहा जे देवा जमनेत्रा दक्षिणसदस्येभ्यो स्वाहा जे देवा विश्वदेवानेत्रा पश्चासदस्येभ्यो स्वाहा जे देवा मित्रावरुणनेत्रा वामरुणनेत्रा उत्तरसदस्येभ्यो स्वाहा जे देवा सोमनेत्राः उपरिषद्भ्यो स्वाहा नमस्ते हरसे शोचिषे नमस्ते शोचिषे अन्यांगुस्ते अस्मन्नुपन्तु हेतय पापकं स्वयं शिवो भव नमस्ते अस्तु विद्वते नमस्ते स्तनय नमे नमस्ते भगवनस्तु जतः समीहसे ॐ नथं विधाधाय ॐ नथं विधाथ च इमां जान्यान् नान्यद जुष्माङ्गमन्तरं बभूव निहारेण पाप्लुता जल्प्या च श्रुतवा उद्धवश्चरन्ति विश्वकर्मा हरिनिष्ठदेव आदिगन्धर्व अभवद्वितीयः तृतीयः पिता औषधजनी औषधिना ममं गर्भं दधात् पुरित्रा वयं सुमव्रते तव मनसु बिभ्रतः प्रजावन्तं हृदेमहि एष ते रुद्रभागसहस्रसाम्बिका तं स्वाहा एष ते रुद्रभागाखुस्ते पशुः अवरुद्रमहिमय देवत्रयम्बक यथानं व्यवसाय संस्करत् जधान जधान व्यवसाय ॐ नवे भेषजमसि भेषजं भवेस्वाय पुरुषाय विषं सुखाय मेषं मेषै त्र्यम्बकं यामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव धनात्मुख्यमामृतात् त्र्यम्बकं यामहे सुगन्धिपतिवेदनम् उर्वारुकमिव धनादित्यमुख्यमामृता एतनिरुद्रवसनपरे मुजवतीः अवतन्वा अवतन्वा पिनाकवसकृतिवसा अहिगुंसन्न शिवसन्ततिः वाजिनं वाजवतु भक्त्यो विस्मरणितविसिक्तममुतोलाय विश्वदेवाभ्यत सम्भूत प्रजया धनेन बाजी हं बाजी स्वपौतस्य रध्यामि भक्यामि बाजे बाजे भूयान् संसविता पुरुषादेवे आपौनन्ते तनुर्घायत्वाय वर्चसे मृडुष्टव शिवतमसि मनसुमना भव परममुख्याय निधाय कृतिवसाननाथ विप्रदाय वै विकिरुद्र विलोहित नमस्तस्तु भगव जास्ते सहसंगुहेतय नमसंयमन्तुता सहस्राणि सहस्रसुवाहस्तव हेतय तासां निशान भगवन् पुरादिनां गन्तुति असंख्याता सहस्राणि रुद्राधिमुन्यं तेषां सहस्रवधुराजन्मसि ॐ हरिः ॐ नमस्ते ॐ सहर्ष शिरसा ଆଉ ଡୁବୁରି ବଡ଼ ବଡ଼ ଡାକି କରିକି ଏତିକି ଆଉ କିଛି କହିଲେନି, କହିଲେ କଥା ବୁଝିବା କି ମତ ମନ କରି କାମ ॐ सद्योजात प्रपद्यामि सद्योजातयवे नमः भवे भवे नाति भवे भवस्वनं नमः भवदेवाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः करुणाय नमः बलाय नमः करुणाय नमः बलप्रबोधनाय नमः सर्वोत्तमनाय नमः नन्दनाय नमः अघुरेभ्यो घोरेभ्यो घोरघोरतरेभ्यो सर्वत्र सर्व सर्वे मङ्गलक्षे स्वाहा नमस्ते रुद्ररूपे विहतपुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। Thank you. ହଉ, ଠାକୁରଙ୍କୁ ପୋଛ, ଭଲ ପାଣିରେ ଗାଧେଇକି ପୋଛ। ଏଠି ନିଅ ବେଲପତ୍ର। ଅଛି ପାଣି? ଅଛି, ଅଛି, ପାଣି ଅଛି। ସରା ଗୋଟେ ପାଣି ନେଇଯାଅ। କ'ଣ ଭସ୍ମ? ତମେ ଏମିତି ହଉଛ ଗଞ୍ଜେଇ କାନ୍ଥରେ ବେଲପତ୍ର। ତମେ ଜାଣିନ। ଆଜି କିଛି କ'ଣ ହଉଛି? ଆଉ କ'ଣ ରହିଲା? ଆଉ ଦିଅ, ଦିଅ, ଦେବା। ସଫା କଲେ ଲିପୁ ହଉଥିବ ବସିକି। ଦିଅ, ଦିଅ, ବେଲପତ୍ର ଦିଅ। ଆଗ ଯାହା ଦବା କଥା ବଡ଼ ଇଏ ପତ୍ର ଦେଇଦିଅ, ନାଡ଼େ ପଛେ ଦବା ସବୁ। କେତେଟା ପତ୍ର ଅଛି ଆଉ? ଏଇ ପତ୍ର କେତେଟା ଅଛି ଆଉ? ସବୁ ପିଲା ଦେବେ। ସବୁ ପିଲାଙ୍କ ପାଇଁ ହବ ନା ନାଇଁ? କେତେ ଜଣଙ୍କ ପାଇଁ ହବ? ଏଇ ଲିପୁ। 5,000 ହିସାବ। କେତେଟା ଅଛି ଆଉ? 10 ଟଙ୍କା ଦେଇଦେବେ ନା? ଗୋଟେ ଦେଇଦେବା, ବାକି ତକ ରଖିଦେବା। ଆଉ କେତେଟା ଅଛି? 11 ବି ସମୁଦାୟ ଅଛନ୍ତି। 11। 11ଟା? ହଁ। ଗୋଟେ 10 ଟଙ୍କା ଦେଇଦିଅ, ଆଉ 10 ଟଙ୍କା ଗୋଟେ ଦିଅ। 10 ଶାଖା ଗୋଟେ ଦେଇଦିଅ। ଗୋଟେ 10 ଟଙ୍କା ଦିଅ, ଆଉ ସବୁ ରଖିଥା ପିଲାଙ୍କ ତରଫରୁ। ଏଇଟା। ଏଇଟା କେତେ? 7, 9, 6, 7 ନହେଲେ 9 ଦିଅ। 7 9 ଦଉନ। ବେଲପତ୍ର ଗଣିଲା ବେଳକୁ ଜ୍ୱର ହେଇଯିବ। 7 9 ଦେଇଦିଅ, ଯାହା ଦଉଛ ଦିଅ। ଯାହା ଦଉଛ ଗୋଟେ ଦେଇଦିଅ। ଏତେ ବାଛ ଡେମ୍ଫି ଚିଣ୍ଡା, ଡେମ୍ଫି ଚିଣ୍ଡି ଦିଅ। ଦିଅ, ଚନ୍ଦନ ମାର ଦିଅ। ନମ ଶିବାୟ ନୀଳକଣ୍ଠେଶ୍ୱର ଯଜମାନସ୍ୟ ନାଗସ୍ୟ ପୁତ୍ର ଦୀପ୍ତିରଞ୍ଜନ ବର୍ମଣ ଧର୍ମପତ୍ନ୍ୟା ଶୁଭଶିବରମଣ୍ୟାः ସର୍ବାଭୀଷ୍ଟ ଶ୍ରୀ ସର୍ବମନଭୀଷ୍ଟ ସିଦ୍ଧये ଶ୍ରୀ ନୀଳକଣ୍ଠେଶ୍ୱର ମସ୍ତକ ପରି ଏ ଅଷ୍ଟଶାଖା ବିଲ୍ୱଦଳ ସମର୍ପୟାମି। କପଡ଼ା দিয়ে ମିଶିବା। ଅଛି ନା? ଦିଅ। କିଏ ସିଏ? ପୂଜା ଦ୍ୱାରା। ବସ୍ତ୍ର ଦିଅ, ପଶୁ ବସ୍ତ୍ର। ନାହିଁ। ଆଉ ଗୋଟେ ନାମାବଳୀ ଅଛି ପରା? ଅଛି ତ, ସେଇଟା ବସ୍ତ୍ର ଦେଇଦେଉନ ଭିତରେ। ଏଇଟା ବସ୍ତ୍ର ଦେଇଦିଅ, ଉତ୍ତରୀୟ ଦେଇଦେବ ନାମାବଳୀ। ଚନ୍ଦନ, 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 ସିନ୍ଦୁର, ଭସ୍ମ ଦେଇଦେଇଛ। ସର୍ବଭୂଷାଧିକ ସର୍ବପାପଂ ହରଂ ଭସ୍ମଂ ଦିବ୍ୟଭାବ ସମନ୍ୱିତ ସର୍ବକ୍ଷେମକର ପୁଣ୍ୟಂ ଭସ୍ମ ତୁଭ୍ୟಂ ପ୍ରତିଗୃହ୍ୟତାମ୍। ବେଲପତ୍ର ଦବା। ହଁ। ବେଲପତ୍ର ଦବା। ହଁ। ରସଗୋଲା ଆସିବ। ହଁ, ଏଇଟା ସବୁ ଲାଷ୍ଟକୁ ପିଲା ଦେବେ ଆଉ। 10ଟା ନାଁ ପଡେ। ଇଏ ଏଠି। ଗୋଟିଏ ଗୋଟିଏ ପକେଇ ଚାଲ। ତାକ କରିଦିଅ। ଗୋଟିଏ ଗୋଟିଏ ଦେଇଦେଉନ। ଗୋଟିଏ ଗୋଟିଏ। ହଁ, 8ଟା 10 ତ ହେଇଛି ଆଉ। ହଉ। 9 ସୁଦ୍ଧା ହବ ଆଉ। त्रिदले द्विगुणाकारं त्रिनेशत्रियायुधं त्रिजन्म पापसंहारं शिवापत्र विशाखे बिल्वपत्रेश्च छिदे कोमलेश्वरि तव पूजा करिष्यामि बिल्वपत्र शिवार्पणं सर्वत्रैलोक्यकर्तारं सर्वत्रैलोक्यपालनं सर्वत्रैलोक्यहर्तारं बिल्वपत्र शिवार्पणं नागाधिराजबले नागहारेण भूषितं नागकुण्डल संयुक्त बिल्वपत्र शिवार्पणं अक्षमालाधर रुद्र पार्वती प्रियवल्लभ चंद्रशेखर मिशाण बिल्वपत्र शिवार्पणं त्रिलोचन दशभुजं दुर्गादेहार्धधारिणं विभूतिचर्चितं देव बिल्वपत्र शिवार्पणं त्रिशूलं धारिणं देव नागाभरण सुन्दरं चंद्रशेखर मिशाण बिल्वपत्र शिवार्पणं गंगाधर अम्बिकानाथ फणिमण्डलमण्डितं कालकाल विगिरीशं च बिल्वपत्र शिवार्पणं शुद्धस्फटिक संघासं सिद्धिकण्ठं कृपानिधि सर्वेश्वर सदानन्द बिल्वपत्र शिवार्पणं सचिदानन्दरूपं च परमानन्दमयं शिवं बागीश्वर चिदाकाशं बिल्वपत्र शिवार्पणं शिपिविष्ट सहस्राख्य दुन्दुभिज्जनिसङ्गिणौ हिरण्यबाहुसेनान बिल्वपत्र शिवार्पणं अरुणं वामनदारुं वास्तवे च वास्तवं ज्येष्ठकनिष्ठ वैषण्य बिल्वपत्र शिवार्पणं हरिकेशव नानिजौ चैव सनातनं अघोररूपकं कुम्भं बिल्वपत्र शिवार्पणं पूर्वजं वरदं जन्मं सूक्ष्मतस्करदायकं नीलकण्ठ जगन्य च बिल्वपत्र शिवार्पणं सुराश्रयं विषहरं वर्मिणे च वरुधिनं महासनं महावीरं बिल्वपत्र शिवार्पणं कुमारं कुशलं कुप्यं वदान्यं च महारथं पाज्यपाज्य च दिव्यं च बिल्वपत्र शिवार्पणं दशकर्ण ललाटाग्रे पंचवक्त्र सदाशिवं अशेष पाप संहार बिल्वपत्र शिवार्पणं नीलकण्ठ जगद्वन्द्य नीलनाथ महामहेश्वरं महापाप हरसं बिल्वपत्र शिवार्पणं चूडामणि कृतं बिन्दु वलयाकृति वासुकीं कैलास निलयं भीमं बिल्वपत्र शिवार्पणं कर्पूरकुन्दधवलं नरकान्नवतारकं करुणामृतसिन्धुं च बिल्वपत्र शिवार्पणं महादेव महात्मानं भुजङ्गाधिपकङ्गणं महापाप हरं देव बिल्वपत्र शिवार्पणं भूतेश खण्डपरशु वामदेव पिनाकिनौ वामे शक्तिधरं विशिष्ट बिल्वपत्र शिवार्पणौ फालेक्षण विरूपाख्य श्रीकण्ठभक्तवश्चलौ नीललोहित खट्वाङ्गं बिल्वपत्र शिवार्पणौ कैलासवासिनं भीम कण्ठरोत्रिपुरान्तकौ वृषाङ्गं वृषभारूढं बिल्वपत्र शिवार्पणौ सामप्रियं स्वरमयं भस्मधूलितविग्रहौ मृत्युञ्जय लोकनाथ बिल्वपत्र शिवार्पणौ दरिद्र दुःखहरणौ रविचन्द्रानलेक्षणौ मृगपाणि चन्द्रमौळि बिल्वपत्र शिवार्पणौ सर्वलोकैकहर्तारं सर्वलोकैकसाक्षिणौ निर्मलं निर्गुणाकारं बिल्वपत्र शिवार्पणौ सर्वतत्त्वात्मकं शम्भं सर्वतत्त्ववितुरकौ सर्वतत्त्वस्वरूपं च बिल्वपत्र शिवार्पणौ सर्वलोकगुरुस्थाणौ सर्वलोकवरप्रदौ सर्वलोकैकनेत्रं च बिल्वपत्र शिवार्पणौ मन्मध्वधारणश्चैव अपवर्गपरात्मकौ कमलाप्रियपूज्यं च बिल्वपत्र शिवार्पणौ तेजमयं महाभीमं सुरभस्मविलेपनौ भवरोगविनाशं च बिल्वपत्र शिवार्पणौ स्वर्गापवर्गफलदं रघुनाथ वरप्रदौ ॐ नागराजसुतागन्ध बिल्वपत्र शिवार्पणौ ॐ नमः मञ्जरीपादजुगणौ शुभलक्षणलक्षितौ फणिराजविराजं च बिल्वपत्र शिवार्पणौ निरामय निराधारं निःसङ्ग निष्प्रपञ्चकौ तेजरूप महारुद्र बिल्वपत्र शिवार्पणौ। सर्वत्रैलोक्यवितरं सर्वत्रैलोक्यमातरं सर्वत्रैलोक्यनाथं च बिल्वपत्र शिवार्पणौ चित्राणवर चिदाभास वृषभेश्वर वाहनौ नीलग्रीव चतुर्भक्तं बिल्वपत्र शिवार्पणौ रत्नकञ्चुकरत्नेश रत्नकुण्डलमण्डितौ नवरत्नकिरीटं च बिल्वपत्र शिवार्पणौ दिव्यरत्नाङ्गुलिकर्ण रत्नाभरणभूषितौ नानारत्नमणिमय बिल्वपत्र शिवार्पणौ रत्नाङ्गुलि अभिलाषं करशाखानखप्रभौ भक्तमानसगेहं च बिल्वपत्र शिवार्पणौ वामाङ्गवाहकविलसदम्बिकावीक्षणप्रियौ पुण्डरीक्यनिवेक्षणं बिल्वपत्र शिवार्पणौ सम्पूर्णं कामदं सौख्यं स्वभक्तेष्टफलपूरकं सौभाग्यदहितकरं बिल्वपत्र शिवार्पणौ नानाशास्त्रगुणोपेत स्फुरन्मङ्गलविग्रहौ विद्याविभेदरहितं बिल्वपत्र शिवार्पणौ अप्रमेयगुणाधारौ वेदकोद्वेदविग्रहौ धर्माधर्मप्रबोधं च बिल्वपत्र शिवार्पणौ गौरीविलाससदनौ जीव पितामहौ कळपन्दभैरवं शुभ्रं बिल्वपत्र शिवार्पणौ सुखदं सुखनाशं च दुःखदुःखनाशनौ दुःखानदानभद्रं च बिल्वपत्र शिवार्पणौ सुखरूपं नृपनाश सर्वधर्मफलप्रदौ अतीन्द्रिय महामाय बिल्वपत्र शिवार्पणौ सर्वलोकिमुखाकारं सर्वलोकिमुखाधिपौ सर्वलोकिमुखाधार बिल्वपत्र शिवार्पणौ जीवाधक्य जीवदवर्जं जीवजीवनरक्षकौ जीवको जीवहरणं बिल्वपत्र शिवार्पणौ विश्वात्मान विश्ववन्द्य वज्राङ्ग वज्रहस्तकौ वज्रेंस वज्रपञ्च बिल्वपत्र शिवार्पणौ गणाधिपगणाधक्यं परवलयाननाशकौ दिगम्बर ध्रुवनाश बिल्वपत्र शिवार्पणौ त्रयम्बकमुडशुलहरिषड्वर्गनाशकौ जितेन्द्रिय वीरभद्रं बिल्वपत्र शिवार्पणौ कुन्देन्दु सङ्गधबलं भालनेत्रभिधिज्वलौ कालाग्निरुद्र सर्वेशं बिल्वपत्र शिवार्पणौ कम्बुग्रीव कम्बुकण्ठ धैर्यजङ्गैर्जवर्धनौ शार्दूलचन ममसनं बिल्वपत्र शिवार्पणौ जगदुत्पत्ति हेतुं च जगत्प्रलयकारकौ पूर्णानन्दस्वरूपं च बिल्वपत्र शिवार्पणौ स्वर्णकेश महातेज पुण्यश्रवणकीर्तनौ। ब्रह्माण्ड एकं शिवार्पणं मन्दारमूलनिलयं मन्दारकुसुमं प्रियं वृन्दारक प्रियतर बिल्वपत्र शिवार्पणं महेन्द्रिय महाबाहु विश्वास परिपूर्णकं सुलभा सुलभ बिलवत शिवार्पणं विजय परसं विलवत शिवार्पणं सुखकर सुखकर सुखदासनं जुगेश सुखदासनं विलवत शिवार्पणं मंगलमंडितं कर्पूर गौर गौरीशं विलवत शिवार्पणं सुरावासनां जगतं जोगिनासिंह विलवत शिवार्पणं उत्तमानन्दं तत्त्वं भक्तकल्पस्तम्भं विलवत शिवार्पणं विचित्रमल्यवसनं दिव्यचन्दं जजितं विश्वमहादिवन्दं च बिल्वपत्र शिवार्पणं कुमारपितरं देवचरितं ब्रह्मसत्रगतमिदं बिल्वपत्र शिवार्पणं लावण्यमुद्राकारं करुणासमाधिं भृगवते बिल्वपत्र शिवार्पणं जटाधारभावाख्याङ्गरक्षभुवनाश्रयं कामदं सर्वदारम्यं बिल्वपत्र शिवार्पणं शिवसन्दं मानाथं महाध्यानपरायणं ज्ञानप्रदं गुरुवासं बिल्वपत्र शिवार्पणं वासुकिरज्ञानञ्च लोकानुग्रहकारकं ज्ञानप्रदं बिल्वपत्र शिवार्पणं स्वसङ्गधारिणं भवं सर्वलोकैकसङ्गरं सुधन्तु शाश्वतदिनं बिल्वपत्र शिवार्पणं शरणागतनाथपरित्राणपरायणं गम्भीरकसर्वदा बिल्वपत्र शिवार्पणं भक्तारं भक्ताहोच्यं करुणजान विष्णु बिल्वपत्र शिवार्पणं क्षेत्रज्ञं क्षेत्रपालं च परार्थकप्रयोजनं व्यम्मकेशव्यम्मेश बिल्वपत्र शिवार्पणं भावज्ञं वर्णमेध क्षतिष्ठतमशासकं हिरण्यगर्भहेमाङ्गं बिल्वपत्र शिवार्पणं दक्षचामुण्डजनकं मुख्यनायकं हिरण्यदेहमर्पं बिल्वपत्र शिवार्पणं महासुन्दरनिलपुष्पणं स्फटिकप्रभौ दिव्यराश्वैदर्भं बिल्वपत्र शिवार्पणं स्थिरस्वधर्मं मानवं ब्रह्मणं च सह विभु जगन्निवास प्रथमं बिल्वपत्र शिवार्पणं। ओम रुद्राक्षमालाभरणं रुद्राक्षप्रियवस्त्रं रुद्राक्षभक्तदत्तं बिल्वपत्र शिवार्पणं फणीन्द्रविलसकण्णहिन्द्रवलयादिन्दं मुनिवन्दे विजयस्तं बिल्वपत्र शिवार्पणं नगेन्द्रविलसकण्णभुजङ्गाभरणं प्रियं दक्षाधरविनाशं च बिल्वपत्र शिवार्पणं मृगेन्द्रचरमोचनं साधकसाधनं सर्वदेवादिपूजनं च बिल्वपत्र शिवार्पणं विनाशनं लिङ्गमूर्ति बिल्वपत्र शिवार्पणं भक्तकल्याणं व्यस्तवेदावेदान्त संसदं कल्पकुतकल्पतां बिल्वपत्र शिवार्पणं घोरपाताग्नि जन्मकरोमि जयतं कपालमालाभरणं बिल्वपत्र शिवार्पणं मातङ्गचर्मवसनं विराटं कुरुतहारकं विष्णुकान्तमदानं बिल्वपत्र शिवार्पणं यज्ञकर्म फलादक्ष यज्ञविघ्नविनाशनं यज्ञेश यज्ञभोक्तार बिल्वपत्र शिवार्पणं कालाधीश कालज्ञं दुष्टनिग्रहकारकं योगिमानसपूजनं बिल्वपत्र शिवार्पणं महोन्नाथ महाकाय महोदर महाभुजं महामुक्तं महामूर्तं बिल्वपत्र शिवार्पणं सुनेत्र सुललाटं सर्वपराक्रमं महेश्वरी देवतनं बिल्वपत्र शिवार्पणं। 2 मिनिट समस्त जगदाधार समस्त गुणसागर सत्य सत्य गुण सत्य सत्य गुण भेद बिल्वपत्र शिवार्पणं माघ कृष्ण चतुर्दशा पूजाहं जगद्गुरु दुर्लभं सर्वदेवानां बिल्वपत्र शिवार्पणं शालग्रामेषु मित्राणां तटकाशतकूपयो कोटिकन्या महाराणं बिल्वपत्र शिवार्पणं दर्शनं बिल्वमुख्यस्य स्पर्शनं पापदासनं अघोर पापसंहार बिल्वपत्र शिवार्पणं तुलसी नीलकुण्डिजमिरामणकं तथा अघोर पापसंहार बिल्वपत्र शिवार्पणं अखण्ड बिल्वपत्रैश्च पूजै नन्दिकेश्वरौ मुच्यते सर्वपापेभ्यो बिल्वपत्र शिवार्पणं शालमृत सदा बुद्ध्या कन्याकोटिसहस्रकं साम्राज्यबुद्धिरानन्द बिल्वपत्र शिवार्पणं दशकोटितुरङ्गाणा स्वमेध सहस्रकं सदा शिवार्पणं चतुर्वेद सहस्राणि भारतादिपुराणां साम्राज्यबुद्धिरानन्द बिल्वपत्र शिवार्पणं सर्वरत्नानमयं च काञ्चनदेवस्थलं समस्तदेवकोटिनां बिल्वपत्र शिवार्पणं अष्टोत्तरशतबिल्व लिङ्गमस्तके अथर्वक्तफलं लभ्य बिल्वपत्र शिवार्पणं काशीक्षेत्रनिवासी च कालभैरवदर्शनं अघोर पापसंहार बिल्वपत्र शिवार्पणं अष्टोत्तरशतश्लोके स्तोत्रे पूजय तथा त्रिसङ्गमुख्यमाप्नोति विश्वपत्र शिवार्पणं दशकोटिसहस्राणां भूरिन्द्र सहस्रकं सर्वकर्तुमय पुण्य बिल्वपत्र शिवार्पणं पुत्र पौत्रादिभोगं भुक्ता तत्त्वसिद्धं अन्ते च बिल्वपत्र शिवार्पणं विप्रकोटिसहस्राणां भक्तदानां तत्फलं तत्फलं प्राप्नुयात् सत्यं बिल्वपत्र शिवार्पणं शिवनाम कीर्तनस्य शिवपादाम्बुज बिभेत् जीवनमुक्त भय सत्य बिल्वपत्र शिवार्पणं अनेकदानफलदत्तं सुखदावकं तीर्थयात्रा बिल्वपत्र शिवार्पणं त्वं मां पालय सर्वत्र पदध्यानकृति तव भावनं शङ्करं नित्यं बिल्वपत्र शिवार्पणं ॐ सत्य सत्य शिवमद्भुतं सच्चिदानन्दविग्रहं नटराजं चिदाकाश बिल्वपत्र शिवार्पणं अष्टोत्तर शिव अष्टोत्तर शतनाम स्तोत्र नारायण सन्नुष्टुजन श्री साम्ब सदाशिवो देवता गौरी उमाशक्तिः श्री साम्ब सदाशिव नीलकण्ठेश्वर मृते अष्टोत्तर शतनामे अष्टोत्तर शत पङ्कज पुष्पदाने विनियोगः। ॐ शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्दिने नमः। ॐ नीललोहिताय नमः। ॐ शङ्कराय नमः। ॐ शूलपाणये नमः। ॐ खट्वाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिपिविष्टाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भवाय नमः। ॐ सर्वाय नमः। त्रिलोकेशाय नमः। ॐ शितिकण्ठाय नमः। शिवप्रियाय नमः। उग्राय नमः। कपालिने नमः कामालये नमः अंधकासुरसुदनाय नमः गंगाधराय नमः ललाटाख्याय नमः कालकालाय नमः कृपानिधये नमः भीमाय नमः परशुहस्ताय नमः मृगबाणाय नमः जटाधराय नमः कैलासवासिने नमः कवचिने नमः कठोराय नमः त्रिपुरान्तकाय नमः वृषाङ्गाय नमः वृषभारूढाय नमः सम्बोधितविग्रहाय नमः सामप्रियाय नमः स्वरमयाय नमः त्रिमूर्तये नमः अश्विनीश्वराय नमः सर्वज्ञाय नमः मम परमात्मने नमः सोमसूर्याग्निलोचनाय नमः हविषे नमः ॐ यज्ञमयाय नमः पंचवक्त्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः ॐ गणनाथाय नमः प्रजापतये नमः हिरण्यरेतसे नमः दुर्धसाय नमः गिरीशाय नमः गिरीशयाय नमः अनघाय नमः भुजङ्गभुजनाय नमः वर्गाय नमः गिरिनन्दने नमः गिरिप्रियाय नमः अष्टमूर्तये नमः अनेकात्मने नमः सात्विकाय नमः शुभविग्रहाय नमः ॐ नमः शाश्वताय नमः खण्डपरशवे नमः अजाय नमः पाशविमोचकाय नमः कृतिवाससे नमः गुरुरातये नमः भगवते नमः प्रमथाधिपाय नमः मृत्युञ्जयाय नमः सूक्ष्मतनवे नमः जगद्व्यापिने नमः जगद्गुरवे नमः व्योमकेशाय नमः महासनाय नमः ॐ जनकाय नमः चारुविक्रमाय नमः रुद्राय नमः भूतवतये नमः स्थानमे नमः अहिबुद्धाय नमः दिगंबराय नमः मूढाय नमः पशुपतये नमः देवाय नमः अव्ययाय नमः हराय नमः पुष्पदन्तभिदे नमः भगनेत्रभिदे नमः ॐ अपरगप्रदाय नमः ॐ अभ्यग्राय नमः ॐ अव्यक्ताय नमः ॐ अनन्ताय नमः ॐ दक्षाधराय नमः सहस्राख्याय नमः तारकाय नमः हराय नमः सहस्रपदे नमः श्री परमेश्वराय नमः श्री सत्य साम्ब सदाशिवाय नमो नमस्ते। महादेवाय ଛୁଆ ସବୁ ଆସ ହାତ ଧରିକି ଯେ ଚଢ଼ିଆ କଥା ବେଲ ପତ୍ର। ଏଠି ସମୀପତ୍ର। କ'ଣ କହୁଛ? ହଁ ହଁ, ଏଠି ଫୁଲମାଳ, ତୁଳସୀ ମଞ୍ଜରୀ, ତୁଳସୀ ମଞ୍ଜରୀ। ଏଇଠି ନିଅ, ଏଇଟା ଦୁବ ବର। ହଁ, ଅଛି ମଞ୍ଜରୀ ଏଥିରେ, ଦୁବ ବରକୋଳି ମଞ୍ଜରୀ ସବୁ ଅଛି। ଅଳ୍ପ ରଖିଥିବ ଦୁବ ବରକୋଳି ଆଉ। Gracias.